ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये अष्टाविंशं दशकं लक्ष्मीस्वयंवरः अमृतप्रादुर्भाववर्णनं। गरलं तरलानलं पुरस्तात् जलधेरुद्विजगाल कालकूटम् अमरस्तुतिवाद मोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थं विमथत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिषु न्यधास्तृधामन्। हयरत्नम् अभूतते भरत्नं द्युतरुश्चाप्सरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी। अमलामवलोक्ययां विलोलः सकलोऽपि स्पृहयां बभूव लोकः। त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत्। सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन्। अभिषेकजलानुपातिमुग्ध त्वदपाङ्गैः अवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताम् अमरादयोऽन्वभूषन्। वरणस्रजमात्तभृङ्गनादां दधती सा कुचकुम्भमन्दयाना पदसिञ्चितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद। गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽपि अविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला। उरसा तरसा ममानिथैनां भुवनानां जननीम् अनन्यभावां त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम्। अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात्। तमसः पदवीम् अदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः। तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरीरुत्थितोऽम्बुराशेः। अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश। ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये अष्टाविंशं दशकं समाप्तम्।